श्वा पोष्य पृथ्वी बहुलान पूर्वे भवातो गायतनगाय संयो विश्वानिनो दुर्गः जातवेदस्युन्दुन्ननावादुरिदादिपर्षि अग्ने अत्रिवन्मनसा कृणानो स्पाकं भूत्यां समर्पमदः धूपमाग्रापयामि वनस्पत्योर्भवे दिव्येर्नानागन्धे सुतंविदः आग्रे सर्वदेवानां धूपोऽयं प्रतिगुख्यता धूपमाग्रापयामि साक्षात् दीपं दर्शयामि धूपदीपान् शुद्धाचमनीयं समर्पयामि अतः नैवेद्यं कृत्वा ओम जातवेदसे सुनवाम सोममराति यतो निदहाति वेदः शनः परशुदुर्गान् विश्वानावे वसन्तुं दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं भैरोचनीं कर्मफले च जुष्टां दुर्गां देवीगं शरणमहं प्रपद्ये सुतरसितरसे नमः अग्ने त्वं वारयानव्यो अस्मान् स्वस्ति दुर्गान् विश्वा पोष्य पृथ्वी बहुलान पर्वे भवातो गायतनगाय संयोः विश्वानिनो दुर्गः जातवेदस्युन्दुन्ननावादुरिदादिपर्षि अग्ने अत्रिवन्मनसा कृणानो स्पाकं भोत्य विदातनूनां पृतनाजितकं सहमानमुग्रमग्निगं भुवेम परमासदस्तात्तु शनः परशुदुर्गान् विश्वाक्षामद्युदृतात्यग्निः प्रत्योषकमेढ्योद्वरसनाश्च होतानं व्यश्चतस्ति स्वाञ्चाग्नेतनवं विप्रयस्त्वा शुभ्यं च सोपगमायजस्व गोभिर्जिष्टमगिजो न चिक्तं तवेन्द्र विष्णोर्सञ्चरेम नाकस्य पृष्ठमपि संवसानो वैष्णवीं लोके हेमादयन्तां कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् श्रीमात्रे नमः కొద్దిగా నీళ్ళు జల నైవేద్యం పెట్టేసేయండి కొద్దిగా నీళ్ళు జలండి ఓం భూర్భువస్వః తస్య పితరవరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్ సత్యం దత్తేన పరిశుంజాతు సమృద్ధోపస్తన్నమసి సకల దేవతాయే నమో నమః యదాశక్తిః प्राणाय स्वाहा अपानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा मध्ये मध्ये पानयं समर्पयामि हस्तो प्रक्षालयामि पादो प्रक्षालयामि मुखे शुद्ध आचमनीयं समर्पयामि ताम्बूलार्दक्षतां समर्पयामि मङ्गलनीराजनम् ओम हिरण्यपात्रं मदो पूर्णं ददाति मधव्यासानीति एकदां ब्रह्मणमुपहारति एकदेव यजमान आयुष्येजो ददाति साम्राज्यं भोज्यं स्वराज्यं वैराज्यं वारमेष्टकं राज्यं महाराज्यमाधिपत्यमयं समन्तपर्याय आयुष्या सार्वभौमः सार्वायुषः सकल देवताये नमो नमः यदाशक्तिः आनंद मंगल कर्पूर नीराजनं समर्पयामि नमस्करोमि हर नमः पार्वतीपतये हर हर महादेव शंभो शंकर भक्तवत्सल भगवान की जय। अतः पादारविन्दयोः वेदोक्त दिव्य सुवर्ण मंत्र पुष्पं समर्पयामि आत्मप्रदक्ष नमस्कारां समर्पयामि अपराधपूर्वक नमस्कारां समर्पयामि। अपराध सहस्राणि क्रियन्ते अहर्निशं मया दासोया मितिमां मत्वा क्षमस्तव रक्ष रक्ष परमेश्वरी महालक्ष्मी देवताये नमो नमः अपराध पूर्वक नमस्कारं समर्पयामि। यशमूर्त्याजनामोक्यतमहाक्रियादशोनो सम्पूर्णतां यादिशुद्ध्यो वन्देतमुच्युतम् ఇలా చూపించి ఇక్కడ వేసి మంత్రహీనం క్రియాహీనం భక్తిహీనం శ్రద్ధాహీనం యత్పూజితం మయా దేవా పరిపూర్ణం తదాస్తు తే అనయా ధ్యాన ఆవాహనాది షోడశోపచార పూజాకి భగవాన్ సర్వాత్మకః ఏవత్ఫలం శ్రీ మహాలక్ష్మీదేవతార్పణమస్తు సర్వే జనా సుఖినో భవంతు లోకా సమస్తా సుఖినో భవంతు సమస్త సన్మంగళాని భవంతు ఓం శాంతి శాంతి శాంతి। यजमानस्य मनस्संकल्पित सकल कार्य दिग्विजया परसिद्धिरस्तु महालक्ष्मी देवता परिपूर्ण महदनुग्रह ओम यो वेदां ब्रह्मणो वेदामृतेनामृतां पुरी तस्मै ब्रह्मज ब्रह्माज
ब्रह्मणोऽसि ब्राह्मण आरुषेय उत्तरे एतो ब्राह्मणो वै सर्वा देवताः सर्वाभिरेवैनं देवता विरुद्धरति यावदेर्वै देवता सा सर्वा वेदविधि ब्राह्मणे वसन्ति तस्मात् ब्राह्मणेभ्यो वेदविभ्यो दिवे दिवे नमस्कृण्यानस्ते लङ्के एर्तये